श्रीगणेशाय नमः। अथ श्री शनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल। स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कङ्काले कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। ॐ शनैश्चरः स्वधाकारी छायाभूः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल। स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं। मामकानां भयं तस्य। स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कङ्काले कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदाम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कङ्काले कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल। स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कङ्काले कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कङ्काले कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते। ॐ शनैश्चरः स्वधाकारे छाया भूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो अञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदाम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कङ्काले कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते। ॐ शनैश्चरः स्वधाकारे छाया भूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो अञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदाम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कङ्काले कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो अञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदाम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कङ्काले कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो अञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कङ्काले कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते।